जय गणेश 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 जय गणेश। ॐ श्री गणेश सहस्रनाम स्तोत्रम्। अस्य श्री गणेश सहस्रनाम स्तोत्रस्य महागणपतिरेव मन्त्रद्रष्टृत्वादृषिः प्रतिपाद्यत्वाद्देवता च अनुष्टुप् छन्दः गं बीजं हुं शक्तिः स्वाहा कीलकम् चतुर्विधफलपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। गां गीं इति षड्दीर्घैः षडङ्गानि। ध्यानम् विनायकं पञ्चमुखं पञ्चास्यमपदं शिवं तं दृष्ट्वा तर्कयद्देवः किमिदं द्विविधो भवम्। अथवा मे वरं दातुमागतोऽयं गजाननः सर्वविघ्नहरं देवं यं ध्यायामि दिवानिशम्। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोद आनन्दो सुरानन्दो मदोत्कटः हेरम्ब शम्बरशम्भुः लम्बकर्णो महाबलः। नन्दनालम्पटो भीमः मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरः वरप्रदः। महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनासनः। कुमारगुरुईशानपुत्रो मूषिकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिसिद्धिविनायकः। विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः सकलः संवितावितः। कूष्माण्डगणसम्भूतः दुर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्घृणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः। ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुत्रः। मयूरान्तस्थो सूर्यमण्डलमध्यगः। कराहतिध्वस्ततः सिन्धुसलिलो पूषदन्तभित् उमाङ्गकेलिकुतुकी मुक्तिदः कुलपालकः। किरीटी कुण्डली हारी वनमाली मनोमयः वैमुख्यहतदृश्यश्रीः पादाहत्याजितक्षितः। सद्यो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणी नादप्रतिष्ठितः। दुःस्वप्नहृत्प्रहसनो गुणी नादप्रतिष्ठितः। सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृत शेखरः। चित्राङ्कस्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपो तारकस्थो पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गणपतिः ध्वजी देवदेव स्मृरर्प्राणदीपको वायुकीलकः। विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्य भूः। शम्भुतेजः शोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः। यज्ञकायो महानादो गिरिवर्ष सुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुच्छ्रुतिः। ब्रह्माण्डकुम्भचिद्व्योमपालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक्। गिरीन्द्रैकरदो धर्मः धर्मिष्ठो सामबृंहितः ग्रहक्षदशनो वाणीजिह्वो वासवनासिकः। कुलाञ्चलासः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजाः सर्पाङ्गुलिको तारकानखः। भ्रूमज्ज संस्थितकरो ब्रह्मविद्यामदोत्कटः व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्नवोदरः। कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गा शैलोरूदग्रजानुकः। पातालजङ्घो मुनिपत् कालाङ्गुष्ठत्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालानि निश्चलः। हृत्पद्मकर्णिकाशायी वियत्केडि सरोरुहः सद्भक्तध्याननिगलो पूजावारि निवारितः। प्रतापी काश्यपसुतः गणपो विटपी बली यशस्वी धार्मिकस्वोजाः प्रमदा प्रमथेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्रा। शिरोधृतपदः ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीः भोगदा भूषितासनः। सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नः सत्यानित्यवतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः। उन्नतप्रपदो गूढगुल्फः संवृतपाष्णिकः पीनजङ्घश्लिष्टजानुः स्थूलो रूपोन्नमत्कटिः। निघ्ननाभिः स्थूलकुक्षिः पीनवक्षाः बृहद्भुजः पीनस्कन्दो कम्बुकण्ठोः लम्बोष्टो लम्बनासिकः। भग्नवामरदस्तुङ्गदक्षिणदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तम्भाकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्र सर्पयज्ञोपवीतवा। सर्पकोटीरकटको सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धो सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतः श्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरबीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्य सर्वशोभा समन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः सर्वदैककरस्याङ्गी बीजपूरगदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशी धृतोत्पलस्याली मञ्जरीभीत् स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः। पूर्णपात्री कम्बुधरो विधूतानि समूहकः मातुलुङ्गधरो चूतकलिका भृत्कुठारवान्। पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिभष्यकः भारती सुन्दरी नादः विनायकरति प्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः रमा रमेश पूर्वाङ्गः दक्षिणो मा महेश्वरः। मही वराह वामाङ्ग रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोद प्रमोदनः। समेधितः समृद्धश्रीः बुद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लतोपघ्नः सदोन्निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविडी शक्तिसत्कृतः। तीव्रा प्रसन्ननयनो ज्वालिनी पालनैकधृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्री अधिष्ठित वसुन्धरः। वसुधारा मनोमोद महाशङ्खनिधि प्रभुः समद्वसुमती मौळी महापद्मनिधि प्रभुः। सर्वसद्गुरु संसेव्यः शोचिष्केश हृदाशयः ईशानमूर्ध्न देवेन्द्रशिखः पवननन्दनः। उग्रः प्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवान् ऐरावतादि सर्वाशा वारणा वरणप्रियः। वज्रादस्त्रपरीवारो गणचण्डसमाश्रयः जयो जयपरीवारो विजयो विजयावहः। अजिताच्युतपादाब्जः नित्यानित्यावतंसितः विलासिनी कृतोल्लासः सौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गल सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः। सुभगा संश्रितपदः ललिता ललिताश्रयः कामिनी कामनः कामः मानिनी केलिलालितः। सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः। नलिनी कामुको वामा रामा ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जः हुं बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासः मदघूर्जितलोचनः। उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिः नित्यसैव दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविनो प्रतिरथो अच्युतो अमृताक्षरः। अप्रतर्क्योऽक्षयो जय्यो अनादश्च अनामयः। अमोघसिद्धिरद्वैतो अघोरो प्रतिमानसः। अनाकारोऽभिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। अखुवाहनकेता च पूरकाखुमहारणः इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीः इक्षुचापनिषेवितः इन्द्रगोपसमानश्री इन्द्रनीलसमद्युतिः। इन्दीवरदलश्यामः इन्दुमण्डलनिर्मलः इन्द्रप्रिय इडाभागा इडाधाम्नेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौळिरीशाना ईशानसुत ईशघः। ईषणत्रयकल्पान्तः ईहामात्रविवर्जितः। विवर्जितः। उपेन्द्र उडुभृन्मौलिः उडेरकबलिप्रियः। उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणी ऊर्ध्वस्वानुज्ज्वलतनुः ऊहापोह दुरासदः। ऋग्यजुस्सामसम्भूति बुद्धिसिद्धिप्रवर्तकः रुचिचित्तैकसुलभः ऋणत्रयविमोचनः। स्वभक्तविघ्ननाशश्च सुरद्विच्छक्तिलोपकृत् विमुखार्चानां लुप्तश्रीः वाता विस्फोटनाशनः। एकारपीठमध्यस्थः एकपादकृतासनः एजिता किल दैत्यश्रीः एजिता किल संश्रयः। ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावतनिभाननः। ओंकारवाच्य ओंकार ओजस्वानोषधि पतिः। औदार्यनिधिरौद्धत्य दुर्या औन्नत्य विग्रहः। सुरनागानामङ्कुशः सुरविद्विषाम् अङ्कुशः। असमस्तविसर्गान्त पादेषु परिकीर्तितः। कमण्डलुधरः कल्पो कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मकर्मफलप्रदः। कदम्बकोरकाकारो कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथको कटिसूत्रभृत्। खर्वो खड्गप्रियो खड्गी खातान्तस्थः खनिर्मलः खर्वाटशृङ्गनिलयो खट्वाङ्गी खदुरासदः। गणाढ्यो गहनो गम्यो गद्यपद्यसुधावर्णवः गद्यगानप्रियो गद्यः गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यः गुह्यागमनिरूपितः गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टा गर्जरिका माली घण्टकुम्भो घटोदरः चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः। चराचरपिता चिन्तामणिचर्वणलालसः छन्दश्चन्दो वपुश्चन्ददुर्लक्ष्यो छन्दविग्रहः। जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपवरो जप्यो जिह्वा सिंहासनप्रभुः। झलज्झल्लोलसद्धानझङ्कारी भ्रमराकुलः टङ्कारस्फारसंरावानुकारी मणिनूपुरः। तापत्रयनिवारी च सर्वमन्तैकसिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः तत्त्वानां परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः। तारकासुरसंहारी। तारकान्तरसंस्थानः तारकस्तारकान्तकः स्थाणुः स्थाणुप्रियो स्थाता स्थावरो जङ्गमो जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः। दन्तप्रभिन्ना भ्रमला दैत्यवारणदारणः दंष्ट्रालग्नद्विपघटो देवार्तनृगजाकृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः ध्यानैकप्रकटो ध्येयः ध्यानो ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नदमध्यप्रतिष्ठितः निष्कळो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योमा परं धामा परमात्मा परं पदः परात्परः पशुपतिः पूर्णमोदकपारवान्। पूर्णानन्दो परानन्दो पुराणपुरुषोत्तमः पद्मप्रसन्ननयनो प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतो प्रणतार्तिनिवारणः फलहस्तो फणिपतिः फेत्कारफणितप्रियः। बाणार्चिताङ्घ्रियुगलो बाणकेलिकुतूहली ब्रह्मा ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहनादाग्रचीत्कारो ब्रह्माण्डावळि मेखलः। भ्रूक्षेपदत्तलक्ष्मीकः भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिः मतिमत्कमलेक्षणः महाबलो महावीरो महाप्राणमहामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्षो लक्षप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः लास्यप्रियो लास्यपदो लाभकृल्लोक विश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुः विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः विश्वबन्धनविष्कम्भधारो विश्वामरप्रभुः। शब्दब्रह्मा समप्राप्यो शम्भुशक्ति गणेश्वरः शास्ता शिखाग्रनिलयो शरण्यो शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारो षडक्षरः संसारवैद्य सर्वज्ञो सर्वभेषज भेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जर भेदनः सिन्धूरितमहाकुम्भः सदसद्व्यक्तिदायकः। साक्षी समुद्रमदनो स्वसंवेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगान रतसुखी। हंसो हस्तिपिशाचीसो हवनो हव्यकव्यभुक् हव्यो हृतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपो क्षमाभर्ता क्षमापरपरायणः क्षिप्रक्षेमकरो क्षेमानन्दो क्षोणीसुरद्रुमः। धर्मप्रदोर्धदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। अभिरूप्यकरो वीरः श्रीपदो विजयप्रदः सर्ववश्यकरो गर्भदोषघ्नो पुत्रपौत्रदः। मेधादो कीर्तिदशोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भः दुष्टचित्तप्रसादनः पराभिचारशवनः दुःखभञ्जनकारकः लवस्त्रुटिः कलाकाष्ठा निमेषो घटिमुहूर्तकः। प्रहरस्य दिवानक्तः अहोरात्रोऽहर्निशः पक्षो मासायनो वर्षाः युगः कल्पो महालयः। राशिस्तारा तिथिर्योगः वारः करण अंशकः लग्नो होरा कालचक्रो मेरुः सप्तर्षयः ध्रुवः। राहुर्मन्दः कविर्जीवः बुधो भौमस्य रविः कालो सृष्टिस्थितिर्विश्वो स्थावरो जङ्गमो जगत्। भूरापोऽग्नि मरुद्व्योमा अहं कृत प्रकृतिः पुमा ब्रह्म विष्णुः शिवो रुद्ररीशक्ति सदा शिवः। त्रिदशाः पितरः सिद्धाः यक्षाः रक्षाश्च किन्नराः साध्या विद्याधरा भूताः मनुष्याः पशवः खगाः। समुद्राः सरितः शैलाः भूतो भव्यो भवोद्भवः साङ्ख्या पातञ्जलो योगः पुराणश्च श्रुतिस्मृतिः। वेदाङ्गश्च सदाचारः मीमांसा न्यायविस्तरः आयुर्वेद धनुर्वेद गान्धर्वो काव्यनाटकः। वैखानसो भागवतो मानुषो पाञ्चरात्रकः शैवः। ततः कालमुखो भैरवश्चासनः। शाक्तो वैनायकः सौरो जैनगूर्हकसंहितः। सदसद्व्यक्तरव्यक्तः सचेतनरचेतनः। बन्धमोक्षसुखो भोगः योगः सत्यरणुर्महत्। स्वस्ति हुं रूप षड्रूप खड्गभ्रुवो स्वधामयः। स्वाहारूपः स्रौषड्रूपो वौषड्रूपो वषण्मयः। ज्ञानविज्ञानहानन्दो बोधः संवितु शमोयमः। एको एकाक्षरो एक एकाक्षरपरायणः। एकाग्रधीरेकवीरो एकानेकस्वरूपधृत्। द्विरूपो द्विभुजो द्व्यक्षा द्विरदो द्विपरक्षकः। द्वैमातुरद्विवदनो द्वन्द्वातीतः दयातिगः। त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्ति स त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः। चतुर्विधोपायकरो चतुर्विधपथप्रदः। चतुराननसम्प्रीतः चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्ति परिवृत्ति प्रवर्तकः। चतुर्धी पूजनप्रीतो चतुर्धीतिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यो पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चताळः पञ्चकरो पञ्चप्रणवभाविकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्षप्रियो पञ्चबाणो पञ्चशिवात्मकः। षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडं गुणमहाह्रदः। षण्मुखो षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मनिरतो षड्रसाश्रयः। सप्तपातालचरणो सप्तद्वीपोरुमण्डितः। सप्तस्वर्लोकमकुटः सप्तः सप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तछन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताधिकेडितासारः सप्तमातृ निषेवितः। सप्तच्छदामोदमदः सप्तच्छन्दो मुखप्रियः। अष्टमूर्ति ध्येयमूर्ति अष्टप्रकृतिकारणः। अष्टाङ्गयोगफलभुक् अष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धः श्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठः श्रीरष्टमातृसमावृतः। अष्टभैरवसंसेव्यः अष्टवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्य हविः प्रियः। नवनागासनाध्यासी नवनिध्यनुशासिताः। नवद्वारघनाधार नवधारनिकेतनः नरनारायणस्तुत्यो नवदुर्गा निषेवितः। नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गः नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशासाव्यापि विग्रहः एकादशादिरुद्रैस्तु स्तुतो एकादशाक्षरः। द्वादशोद्दण्डदोर्दण्डः द्वादशाङ्कनिकेतनः त्रयोदशभिधा भिन्न विश्वदेवादिदैवतः। चतुर्दशेन्द्रप्रभवो चतुर्दशमनुप्रभुः चतुर्दशादिविद्याढ्यो चतुर्दश जगत्प्रभुः। साम पञ्चदशो पञ्चदशी सीतांशु निर्मलः षोडशाधारनिलयो षोडशस्वर मातृकः। षोडशां तपदावासो षोडशेन्दुकलात्मकः सप्त सप्तदशी सप्तदश सप्तदशाक्षरः। अष्टादशद्वीपपतिः अष्टादशपुराणकृत् अष्टादशौषधिः षष्ठा अष्टादशमविस्मृतः। अष्टादशलिपिव्यष्टि समिष्टिज्ञानकोविदः एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवाधीशो चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतरष्टत्रिंशत्कलातनुः। समदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणिः पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तिशो पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणिः त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः। अष्टषष्टिमहातीर्थक्षेत्रभैरव भावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिक प्रभुः। शतानन्दः शतमकः शतपत्रायते क्षणः शतानीकशतधृतः शतधारपरायुधः। सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्राक्षरसंयोगी। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। फणामण्डलसाहस्र फणिराजकृतासनः। दशसाहस्रफणाभृत्फणिराजकृतासनः। 88 सहस्रौघ महर्षिस्तोत्रयन्त्रितः। महाकायो महात्मापि चण्डिलश्चेष्टदोरसः। आधारश्च वेदमयो हेरम्ब स्कन्दपूर्वजः। लक्षाधीश प्रियाधारो लक्षाधर मनोमयः। चतुर्लक्षजपप्रीतो चतुर्लक्षप्रकाशितः। 84 लक्षाणां जीवनां देहसंस्थितः। कोटिसूर्यप्रतीकाशो कोटिचन्द्रांशु निर्मलः। कोटियज्ञप्रमथनो कोटियज्ञफलप्रदः। शिवा भवाद्यष्टकोटि विनायक दुरन्धरः। सप्तकोटिमहामन्त्र मन्त्रितावयवद्युतिः। 33 कोटिसुरश्रेणी प्रणतपादुकः। अनन्ता देवता सेव्यः अनन्तशुभदायकः। अनन्तनामानन्त श्री अनन्तानन्त सौख्यदः। सौख्यदः सौख्यदः। इति श्रीमहागणाधिपति सहस्रनामस्तोत्रम् सम्पूर्णम्।